श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति।
श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती
अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे
ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं
देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं
देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा
दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शन सिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा
दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति।
श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं
नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो
भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्री ह्रीं क्लीं नमो भगवती अन्नपूर्णे
ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीह्रीं क्लीं नमो भगवती अन्नपूर्णे
ममाभिलषितमन्नं देहि देहि स्वाहा दर्शनसिद्धि भवति। श्रीं क्लीं नमो भगवती।